नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मरे नमः हिरण्याक्षेपौत्रिप्रवरबुषः देवभवदा हदेशोक्रोधग्लपितधृतिरेदस्य सहज हिरण्यप्रारम्भक्कशिपुरमरारादिसदसि प्रतिज्ञामादेने तव किल वधार्थम् मुररिवो विधातारम् घोरम् सखलु तपसि त्वानचिरद पुरःसाक्षात्कुर्वन् सुरनरमृगाध्यैरनिधनम् वरं लत्वादृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्दन्निन्द्रादहरददिवम् त्वामगणयन् निहन्तुम् त्वाम्भूयस्तव पदमभक्तस्य दरिवो बहिर्दृष्टेरन्दर्द्यदिध हृदये सूक्ष्मवपुष नदन्नुच्चैस्तत्राप्यहिलभुवनान्देजमृगयन् धियायादं मत्वा सखलु खलु चिदकाशीनिवृदे तदोऽस्य प्रह्लादः समजनिसुधो गर्भवसदौ मुनेर्वीणापाणेरधिगदभवन् भक्तिमहिमा स वै जात्यादैत्यं शिशुरभिसमेत्य त्वयिरधि गदस्त्वल्भक्तानां वरद परमोदाहरणदा सुरारीणाम् हास्यं तव दा चरणदास्यं निजसुदे सदृष्ट्वा दुष्टात्मा गुरुभिरशिशिष्य चिरममु गुरुप्रोक्तम् नु चासौविदमिदमभद्राय दृढमित्यभाकुर्वन् सर्वम् तव चरणभक्त्यैव ववृधे अधीतेषु श्रेष्ठम् किमिति परिभृष्टेधये भवल्भक्तिं वैयामभिगदति पर्याकुलदृधि गुरुभ्यो रोषित्वा सहज मदिरस्येत्यभिविदन् बधोपायानस्मिन् व्यदनुदभवल्पादशरणे सशूलैराविद्ध सुबहुमधिरो दिग्गजगणै महासर्प्रैदष्टोऽप्यनशनगराहारविदुदा गिरीन्द्रावक्षिप्त्योऽप्यहः परमात्मन्नै विभो त्वयि